नमो नमः महोदयः। नमः सर्वेभ्यः नमः। नमः महोदय। नमः। नमो नमः आचार्य। सर्वेभ्यः नमः। महोदयः 10 जनाः अभवन् इदानीं प्रारम्भं करोमि। अस्तु महोदय। महोदयः ह्यस्तनम् एव किञ्चित् अभ्यासं कृत्वा अहमेव पुनः कर्तुमिच्छामि। अस्तु महोदय। सर्वेभ्यः नमः। या सृष्टिः स्रष्टुराद्या वहति विधिहुतं या हविर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजा प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिः प्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। आं नमः महोदयः। इदानीम् अस्यां दशरूपकक्षायाम् अद्यतनं व्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि। महोदयाः। अस्तु। अधुना तृतीय प्रकाशस्य विषयाः विवेच्याः सन्ति। तत्र तृतीय प्रकाशे सर्वप्रथमं भारती वृत्त्याः उल्लेखः अस्ति। द्वितीयस्य प्रकाशस्य अन्ते तत्र उक्तमासीत् यत् तिस्रः याः वृत्तयः भवन्ति कैशिकी सात्वती आरभटी च तदनन्तरं चतुर्थी वृत्ति अस्ति भारती इति यस्याः विवेचनम् अग्रे भविष्यति। भवतु अत्र विवेचनं जायमानमस्ति भारतीवृत्त्याः। भारतीयवृत्तिविषये उक्तमस्ति यत् एषा वृत्तिः अस्ति। एषा वृत्तिः कीदृशी भवति? संस्कृतप्राया, अर्थात् यस्य प्रयोगं नटाश्रयः भवति। अत एव नटाश्रयः भवति, अर्थात् पुरुषपात्रद्वारा प्रयोज्यः भवति। अत एव संस्कृतं तु तत्र भविष्यत्येव, परन्तु संस्कृतप्राय अर्थात् कुत्रापि संस्कृतं न भवेत् तथापि भारतीयवृत्त्याः निबन्धनं भवति। अतः भारतीयवृत्त्याः चत्वारः भेदाः सन्ति। ते भेदाः सन्ति प्ररोचन, वीथि, प्रहसनम्, आमुखम्। प्ररोचनविषये उक्तमस्ति यत् उन्मुखीकरणं तत्र प्रशंसातः प्ररोचना, अर्थात् प्ररोचनायाम् उन्मुखीकरणार्थम्, अर्थात् नाट्यवस्तुनः प्रति जिज्ञासा उत्पादनार्थं तस्याः प्रशंसा भवति। अतएव प्रशंसातः प्ररोचना। इत्थं प्ररोचनायां प्रथमे भेदे किं भवति? यत्
नाट्यवस्तूनि किं विशिष्टमस्ति तस्य प्रशंसा तत्र विधीयते। अतएव प्रशंसातः अयं भेदः प्ररोचन इति अस्ति। तर्हि प्रथमभेदः प्ररोचन इति। तदनन्तरम् अस्ति वीथिः प्रहसनं च। वस्तुतः वीथिः प्रहसनं च रूपकस्य भेदद्वयं स्तः। अतएव तत्र तत्र अर्थात वीथ्या विवेचनक्रमे प्रहसनस्य विवेचनक्रमे च तयोः विवेचनं भविष्यति विस्तरेण। पुनश्च चतुर्थः भेदः अस्ति आमुखम्। एतदर्थमेव अत्र उक्तमस्ति वीथि प्रहसनं चापि स्वप्रसङ्गेऽभिधास्यते। स्वप्रसङ्गे वीथि प्रहसनं च अपि अभिधास्यते। अर्थात द्वयोः विवेचनं तत्तत् समये भविष्यति। अर्थात वीथि इत्यस्य विवेचनक्रमे वीथेः विवेचनं भविष्यति, प्रहसनस्य विवेचनक्रमे प्रहसनस्य विस्तरेण विवेचनं भविष्यति। अतएव अत्र विस्तरेण विवेचनं न करोमि इति आशयः अस्ति धनञ्जयस्य। अग्रे उक्तमस्ति यत् विथ्यङ्गान्यामुखाङ्गत्वात् उच्यन्ते त्रैव तत्। अत्र उक्तमस्ति यत् आमुखं किं भविष्यति तस्य परिभाषा अग्रे भविष्यति, परन्तु अत्र उक्तमस्ति यत् आमुखाङ्गानि बहूनि भवन्ति तथैव विथ्यङ्गानि बहूनि भवन्ति। पुनश्च विथ्यङ्गानि आमुखाङ्गानि च एक एव सन्ति। अतएव यद्यपि वीथि इत्यस्य विवेचनम् अग्रे भविष्यति, परन्तु आमुखस्य विवेचनम् अत्र भविष्यति। तर्हि आमुखस्य विवेचनक्रमे आमुखाङ्गानां विवेचनं भविष्यति। तर्हि आमुखाङ्गानां यत् विवेचनम् अस्ति तदेव विथ्यङ्गानां विवेचनम् अस्ति। अतएव यद्यपि वीथि इत्यस्य विवेचनम् अग्रे, किन्तु आमुखाङ्गानां विवेचनम् अत्र भविष्यति। अतएव परम्परया विथ्यङ्गानां विवेचनं भविष्यत्येव। अतएव यद्यपि समयः विथ्यङ्गानां विवेचनस्य नास्ति, परन्तु आमुखाङ्गानि यानि भवन्ति तानि एव विथ्यङ्गानि अपि भवन्ति। अतएव आमुखाङ्गानां विवेचनक्रमे विथ्यङ्गानां विवेचनं जातमेव। इदमेव वस्तु अत्र अस्ति। अयमेव विषयः अत्र विवेच्यः अस्ति। तस्मिन् विषये पुनः पठामः। विथ्यङ्गान्यामुखाङ्गत्वात् उच्यन्ते अत्रैव। अत्रैव उच्यन्ते अर्थात एतेषां विवेचनक्रमे एव, आमुखाङ्गानां विवेचनक्रमे एव विथ्यङ्गानाम् अपि विवेचनं भविष्यत्येव। अधुना किं नाम आमुखम्? एतस्मिन् विषये उक्तमस्ति तत् पुनश्च आमुखं किं भवति एतस्मिन् विषये उच्यते। सूत्रधारो नटीं ब्रूते मार्सवाथ विदूषकं स्वकार्यं प्रस्तुताक्षेपि चित्रोक्त्या यत् तदामुखम्। आमुखम् इत्यस्य परिभाषा चित्रोक्त्या तत् तदामुखम्। चित्रोक्त्या विचित्रोक्त्या किंचित विशिष्ट प्रणाल्या या उक्ति भवति तया उक्त्या
आमुखं भवति। तत्र अन्यत् किम् अस्ति तर्हि सूत्रधारो नटीं ब्रूते मार्सं वाथ विदूषकम्। यः सूत्रधारः भवति सः नटीं प्रति वदति, मार्सं प्रति वदति अथवा विदूषकं प्रति वदति। अर्थात परस्परं वार्तालापे एकः सूत्रधारः तु भविष्यत्येव, सः निर्धारितः, परन्तु अन्यत् पात्रं कः भवेत् एतस्मिन् विषये अत्र उक्तमस्ति यत् नटी भवेत्, मार्सः भवेत् अथवा विदूषकः। अर्थात त्रिषु मध्ये कोऽपि एकः भवितुम् अर्हति। यत्र तत्रापि वयं पश्यामः यत् नटी अपि भवति, विदूषकः अपि भवति अथवा मार्सः अपि भवति, नटी अपि भवति। अनेन प्रकारेण नाटककाराः प्रयोगं कृतवन्तः सन्ति, परन्तु सूत्रधारः तु निश्चयेन आमुखे भवेत् एव। अतएव द्वयोः मध्ये वार्तालापक्रमः भवेत्। तत्र एकः भविष्यति सूत्रधारः, अन्ये भविष्यन्ति नटी भवेत्, मार्सः भवेत्, विदूषको वा भवेत्। पुनश्च स्वकार्यं प्रस्तुताक्षेपी, स्वकार्यं प्रस्तुताक्षेपी, स्वकार्यस्य तत्र निवेशनं तैः क्रियेत। अर्थात नाट्यं कीदृशम् अस्ति तस्य उल्लेखः आमुखे भवेत्, परन्तु सः उल्लेखः कीदृशः भवेत् चित्रोक्त्या। अर्थात इत्थमपि न भवेत् यत् किं वर्णनीयमस्ति तत् सर्वं स्पष्टतया भवेत् एव, तर्हि नाट्यं कथं भविष्यति। नाट्ये तु अग्रे बहवः एतादृशाः विषयाः भविष्यन्ति ये औत्सुक्यं जनयिष्यन्ति, तर्हि पूर्वमेव औत्सुक्यस्यापि विवेचनं न भवेत्, परन्तु तत्र किमपि तु भवेत् येन जनाः तस्मिन् नाट्ये उत्सुकाः भविष्यन्ति। इत्थं चित्रोक्त्या आमुखस्य विषयः स्थापितो भवेत्। इत्थं सूत्रधारो नटीं ब्रूते मार्सं वाथ विदूषकम्। सूत्रधारः नटीं प्रति कथयति, मार्सं प्रति कथयति अथवा विदूषकं प्रति कथयति। अर्थात सूत्रधारातिरिक्तं एषु त्रिषु मध्ये कोऽपि एकः पात्रः भवेत्, तयोः वार्तालापः भवति। तस्मिन् वार्तालापे किं भवति, स्वकार्यं प्रस्तुताक्षेपी यत् कार्यमस्ति, यत् नाट्यवस्तु अस्ति तस्य स्थापनं भवेत्, परन्तु तत्र चित्रोक्त्या अर्थात विचित्रोक्त्या किञ्चित् वस्तु स्थापितं भवेत्। तर्हि एतादृशी या स्थितिः भवति सा स्थितिः आमुखम् इति। तर्हि आमुखे अनेन प्रकारेण नाटकस्य आरम्भः क्रियते। तद्विषये उक्तमस्ति प्रस्तावना वा तत्र स्युः कथोद्घातः प्रवृत्तकं प्रयोगातिशयश्चाथ विध्यङ्गानि त्रयोदश। प्रस्तावना वा प्रस्तावना आमुखस्यैव अपदं नाम अस्ति प्रस्तावना इति। अर्थात
दर्पणे अस्ति आमुखम तत्तु विज्ञेयम नाम्ना प्रस्तावनापिता भरतेन भरत नाट्यशास्त्री अपि वाक्यमस्ति। अर्थात् आमुखम एव प्रस्तावना कथ्यते अथवा प्रस्तावना एव आमुखं कथ्यते। प्रस्तावना इत्यस्य आङ्ग्लभाषायां प्रयोगः यः भवति सः प्रोलोग् इति कथ्यते। प्रोलोग् तर्हि प्रोलोग् रूपेण पाश्चात्य नाटकेषु यः विषयः स्थाप्यते स एव विषयः प्रस्तावना रूपेण अस्माकं नाटकेषु भवति। तस्य अपरं नाम आमुखम्। अस्तु, तर्हि प्रस्तावना वा प्रस्तावना तत्र स्युः कथोद्घातः प्रवृत्तकं प्रयोगात् विषयश्चाथ अग्रे अस्ति विध्यङ्गानि त्रयोदश। विध्यङ्गानि त्रयोदश भिन्न प्रस्तावना दृष्ट्या ततः पूर्वं यदुक्तमस्ति सः एव विषयः। किं तत्र अस्ति? तत्र स्युः कथोद्घातः प्रवृत्तकं प्रयोगातिशयश्च। अर्थात् प्रस्तावनायां त्रिविधा स्थितिः भवितुमर्हति। सा प्रस्तावना कथोद्घात रूपेण भवेत्, प्रवृत्तक रूपेण भवेत् अथवा प्रयोगातिशय। अर्थात प्रयोगातिशय नहीं, अर्थात प्रस्तावना अथवा आमुखम त्रिभिः रूपेषु कस्मिंश्चित् रूपेण प्रयोज्यः भवेत्। त्रीणि रूपाणि कानि कानि? कथोद्घातः भवेत्, प्रवृत्तकं भवेत् अथवा प्रयोगातिशय। इदं सर्वम् उक्त्वा तदनन्तरम् उक्तमस्ति यत् विध्यङ्गानि त्रयोदश भवन्ति। वस्तुतः श्लोकेषु अतएव एकं वाक्यम् आगच्छति अस्माकं संस्कृते यत् गद्यं कवीनां निकषं वदन्ति। गद्यरचनायां कवीनां निर्णयः जायते यत् सः कविः कीदृशः अस्ति। श्लोकनिर्माणे छन्द दृष्ट्या किमपि किमपि काव्यकाराः लिखन्ति, स्थापयन्ति। अतएव एषः भिन्नः विषयः अस्ति यत् विध्यङ्गानि त्रयोदश भवन्ति। परन्तु सः केवलं प्रस्तावना दृष्ट्या केवलं एतादृशम् एव वस्तु अस्ति यत् आमुखम् एव प्रस्तावना भवति। प्रस्तावनायां कथोद्घातः भवति अथवा प्रवृत्तकं भवति अथवा प्रयोगातिशयः भवति। इत्थं त्रिविधा प्रस्तावना जायते। अस्तु, अग्रे भवामः। कथोद्घात प्रस्तावनायाः प्रथमं रूपं कथोद्घातः इति। तर्हि कथोद्घाते किं भवति? किं नाम कथोद्घातः? तद्विषये उक्तमस्ति स्वेतिवृत्तसमं वाक्यम् अर्थं वा यत्र सूत्रिणः गृहीत्वा प्रविशेत् पात्रं कथोद्घातोद्विधैव सः। अत्र अस्ति किं यत् स्वेतिवृत्तसमं वाक्यम् अर्थं वा यत्र सूत्रिणः, सूत्रिणः अर्थात् सूत्रधारस्य
स्वेतिवृत्तसमं वाक्यम् अर्थं वा यत्र गृहीत्वा प्रविशेत् पात्रं सः कथयति। अर्थात अत्र उच्यते यत् सूत्रधारस्य वाक्यं गृहीत्वा यत्र पात्रस्य प्रवेशः भवति सः कथोद्घातः भवति। परन्तु कथोद्घाते अपि द्विविधा सरणी अस्ति, प्रकारद्वयं भवितुमर्हति। किं किं? स्वेतिवृत्तसमं वाक्यम् अर्थं वा स्व इतिवृत्तसमं स्वकीयम् इतिवृत्तम् इतिवृत्तम् अर्थात वस्तु कथा वस्तु कथानकं तत्र वाक्यम् अर्थं वा वाक्यं गृहीत्वा अथवा वाक्यार्थं गृहीत्वा। वाक्यं गृहीत्वा अथवा वाक्यार्थं गृहीत्वा। वाक्यं गृहीत्वा अर्थात सूत्रधारस्य किमपि यत् वाक्यं भवति तत् वाक्यम् एव स्वीकृत्य तदा पात्रस्य प्रवेशः भवेत्। अर्थात सूत्रधारेण यत् उक्तम् अस्ति तस्य अर्थं गृहीत्वा। अर्थात साक्षात् सूत्रधारेण यस्य वाक्यस्य प्रयोगः कृतः अस्ति तत् वाक्यमेव साक्षात् गृहीत्वा। यदि नाटकस्थिते नाटके अर्थात प्रस्तावनानन्तरं यत् नाटकस्य आरम्भः भवति तत्र तं वाक्यं गृहीत्वा अथवा तं वाक्यार्थं गृहीत्वा कथोद्घातः आगच्छति। अतएव कथोद्घातस्य द्वैविध्यम् अस्ति। केन प्रकारेण द्वैविध्यम्? यत् वाक्यं गृहीत्वा अथवा वाक्यं तर्हि स्वेतिवृत्तसमं वाक्यं स्व इतिवृत्तं यथा अग्रे कथा मध्ये स्वयमेव कट् जातम् आसीत्। आं महोदय। लिखित्वा आगतम् आसीत् यत् someone has disconnected you भवतु यन्त्रस्य यन्त्रणा अस्ति। अस्तु अस्तु तर्हि अत्र कथोद्घातविषये उक्तमस्ति यत् स्वेतिवृत्तसमं वाक्यं स्व इतिवृत्तसमम् अर्थात नाटके यत् इतिवृत्तम् अस्ति तद् इतिवृत्तं गृहीत्वैव तु सूत्रधारः किमपि कथयिष्यति तर्हि तद्दृष्ट्या यत् वाक्यं तेन उक्तम् अस्ति तद् वाक्यमेव साक्षात् गृहीत्वा अथवा तस्य वाक्यस्य अर्थं गृहीत्वा यदि पात्रस्य प्रवेशः भवति अग्रे तदा कथोद्घातः भवति।
इत्थं द्वैविध्यं जातं वाक्यं गृहीत्वा वाक्यार्थं गृहीत्वा अत्र उदाहरणरूपेण अस्ति वाक्यं यथा रत्नावल्यां यौगन्धनाः प्रवेशं करोति द्वीपान्यस्मादपि इति अत्र अस्ति किं प्रस्तावनायां सूत्रधारः द्वीपादन्यस्मादपि इत्थं वाक्यं पठति तं वाक्यम् एव गृहीत्वा यौगन्धनायण रङ्गमञ्चोपरि उपस्थितो भवति अतएव एतादृशः कथोद्घातः प्रथमप्रकारकः यत् तद्वाक्यम् अर्थात् तद्वाक्यं किं द्वीपात् अन्यस्मादपि इति वाक्यं साक्षात् गृहीत्वैव यौगन्धरायणस्य प्रवेशः रङ्गमञ्चोपरि भवति इत्थम् अत्र कथोद्घातः प्रथमप्रकारकस्य द्वितीयमस्ति वेणीसंहारे वेणीसंहारे अयम् अंशः बहु प्रसिद्धः अस्ति अस्माकं विश्वविद्यालये बहुकालपर्यन्तं वेणीसंहारः भट्टनारायणस्य अस्ति तस्य एम् ए कक्षायाम् अध्यापनं भवति स्म तत्र अस्ति किं पूर्णम् अहं न कथयिष्यामि तत्र सूत्रधारः कथयति अधस्तन चरणमस्ति स्वस्था भवन्तु कुरुराज सुता सभृत्या सूत्रधारः कथयति यत् कुरुराज सुता सभृत्या भृत्यैः सह कौरववंशिनः भृत्यैः सह अर्थात परिजनैः सह स्वस्था भवन्तु स्वस्थरूपेण निवासं कुर्वन्तु इदं वाक्यं सूत्रधारस्य वाक्यं यदा भीमः शृणोति तदा सः रङ्गमञ्चोपरि आगच्छति तत्र तथैव श्लोकम् एकं तत्र उक्त्वा तत्र अधस्तं चरणमस्ति तत्र स्वस्था भवन्तु मयि जीवति धार्तराष्ट्रा अत्र प्रश्नवाचकम् अस्ति सूत्रधारः कथयति यत् कौरववंशीयाः सर्वे परिजनैः सह स्वस्थाः निवसन्तु सः कथयति यत् मम अहं यावत् पर्यन्तं जीवनं धारयामि तावत् पर्यन्तं कौरवाः स्वस्थरूपेण भविष्यन्ति किम् स्वस्था भवन्तु मयि जीवति धार्तराष्ट्रा अत्र प्रश्नवाचकः अस्ति यत् मयि जीविते सति ये धृतराष्ट्रस्य पुत्राः कौरवाः सन्ति ते कथं जीवनं स्वीकरिष्यन्ति तेषां जीवनं न भवितुमर्हति अत्र स्वस्था भवन्तु मयि जीवति धार्तराष्ट्रा तथैव अस्ति परन्तु तस्य वाक्यस्य अर्थं गृहीत्वा अत्र भीमस्य प्रवेशः अस्ति अतएव स्वस्था भवन्तु मयि जीवति धार्तराष्ट्रा अत्र व्यङ्ग्यस्य एका विशिष्टा शैली अपि अस्ति किञ्चित् ध्वनि परिवर्तनं कृत्वा वाक्यं तदेव परन्तु वाक्ये किञ्चित् यदि वयं वदामः तदा तत् किमुच्यते
महोदय वक्रोक्ति इति वक्तुं शक्यते वा? नहीं, वक्रोक्तिः नास्ति, व्यङ्ग्यम् अस्ति। ओ कथयतु भवान् एव कथयतु। काकु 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 इति अस्ति। तारकान् शुक्लः उक्तवान् यत् काकुः इति अस्ति, उच्चारणं वाक्यं तदेव, परन्तु उच्चारणम् इत्थं क्रियते। यथा सामान्यतया वयं कथयामः, हाँ हाँ मैं जानता हूँ कि तुम खूब पढ़ते हो, अर्थात मैं जानता हूँ कि तुम नहीं खूब पढ़ते हो। तर्हि इत्थं वाक्यं तदेव अस्ति। एकः श्लोकः तथैव आगच्छति, उपकृतं बहुतत्र किमुच्यते, सुजनता प्रहिता भवता परं विदधतीदृशमेव सदा सखे सुखितमास्व ततः सरदां सतम्। यदि अपकारिणं प्रति यदि कोई कथयति, आपने मेरा बहुत उपकार किया है। इसी तरह से रहते हुए आप 100 वर्षों तक जीवित रहिए। इसका मतलब कि आपने तो बहुत मेरा उपकार किया है, आप 100 वर्ष क्या, जल्दी से जल्दी आपकी मृत्यु हो जाए। वाक्यं तदेव अस्ति, परन्तु अर्थः भिन्नः अस्ति। अयं श्लोकः भिन्नरूपेण तत्र उक्तः अस्ति, परन्तु अत्रापि काकु एव अस्ति। तर्हि काकु माध्यमेन अत्र भीमः कथयति यत् मयि जीवति धार्तराष्ट्रः स्वस्था भविष्यन्ति, अर्थात कथमपि न। तर्हि इत्थं वाक्यार्थं गृहीत्वा भीमस्य प्रवेशः द्वितीय प्रकारकः कथोद्घातः अत्र अस्ति। कथायाः उद्घातः, कथायाः आगमनम्, इत्थं प्रथमः भेदः कथोद्घातः इति। द्वितीयः भेदः अस्ति प्रवृत्तकम्। काल साम्य समाक्षिप्त प्रवेशः स्यात् प्रवृत्तकम्। काल साम्य समाक्षिप्त प्रवेशः, काल साम्यं स्वीकृत्य रंगमंचोपरि पात्रस्य प्रवेशः भवति, तदा प्रवृत्तकम् इति। काल ऋतु ऋतु इत्यादिकं स्वीकृत्य यदा कोऽपि रंगमंचोपरि उपस्थितो जायते, तदा एतादृशम् आमुखं प्रवृत्तकम् इति उच्यते। अत्र श्लोके अस्ति, आसादित प्रकटित निर्मल चंद्रहास प्राप्तः शरत् समय एष विशुद्ध कांतः उत्थाय गाढतमं घन कालमुग्रं रामो दशास्यमिव संभृत बन्धुजीवः। अत्र शरत् समयस्य उल्लेखः अस्ति, शरत् कालस्य उल्लेखः अस्ति। तत्र श्लेषद्वारा द्वयोः अर्थयोः विवेचनम् अस्ति। बन्धुजीव, बन्धुजीव इति एकं वनस्पति, बन्धुभिः जीवनं धारितवन्तः दशास्यम् इव रामः। एषः रामस्यापि वर्णनम् अस्ति। अतएव ऋतुदृष्ट्या कालदृष्ट्या अस्य विवेचनक्रमे येन रामस्य प्रवेशः अत्र उक्तः अस्ति, तेन अत्र किमस्ति प्रवृत्तकम्। तर्हि इत्थम् आमुखं यत् भविष्यति तत् आमुखं प्रवृत्तकम् इति। अधुना आमुखस्य तृतीयः भेदः। तृतीये भेदे किमस्ति? प्रयोगातिशयः। प्रयोगे
आतिशय्यम किंचित कश्चित विशिष्ट प्रयोग एषोऽयमित्युपक्षेपात् सूत्रधार प्रयोगतः पात्र प्रवेशो यत्रैष प्रयोगातिशयो मतः तर्हि यत्र पात्र प्रवेशः एष अनेन प्रकारेण भवेत् सः प्रयोगातिशयम् आमुखं भविष्यति। इत्थं प्रयोगातिशय किं भवति तस्य उपरितम् एषोऽयम् इत्युपक्षेपात् सूत्रधार प्रयोगतः एषोऽयम् अहमेषः इति उपक्षेपात् अनेन प्रकारेण तस्य प्रयोगं कुर्वन् सूत्रधार प्रयोगतः सूत्रधारः तवान् अस्ति तस्य वाक्ये यत् उक्तमस्ति तं गृहीत्वा एव अहम् एषः आगच्छामि। अनेन प्रकारेण यदि रङ्गमञ्चोपरि पात्रप्रवेशः भवति तत् प्रयोगातिशयः इति। यथा वयम् अस्य उदाहरणं जानीमः। इदं नाटकम् अस्माभिः सर्वैः पठितमस्ति अभिज्ञानशाकुन्तलम्। अभिज्ञानशाकुन्तले किं भवति सः नटी सूत्रधारयोः मध्ये वार्तालापः प्रचलति। तस्मिन्नेव समये सा एकं गीतं श्रावयति। तदा सः कथयति सूत्रधारः यत् अहं तवास्मि गीतरागेण हारिणा प्रसभमृतः एष राजेव दुष्यन्तः सारङ्गेनातिरङ्गसा। यत् भवत्याः गीतेन तथैव अहं कृतः यथा एष राजा दुष्यन्तः सारङ्गेन मृगेण अपहृतो जायते। तर्हि इत्थं सूत्रधारस्य वचनम् एव गृहीत्वा तदनन्तरं दुष्यन्तस्य प्रवेशः भवति। यत् तथैव यथा उक्तमस्ति पूर्वं तथैव रङ्गमञ्चोपरि मृगस्य अनुसरणं कुर्वन् आगच्छति। तर्हि इत्थम् अत्र प्रयोगातिशयः अस्ति। अनेन प्रकारेण प्रयोगातिशयः अस्ति। मम यथा अहम् उक्तवान् एव यत् मम कार्यमस्ति मुद्राराक्षसे। मुद्राराक्षसे किञ्चित् भिन्नतया प्रयोगातिशयस्य तत्र कथोद्घातः अपि वक्तुं शक्यते। अनेन प्रकारेण तत्र नाटकस्य रङ्गमञ्चे नायकस्य चाणक्यस्य प्रवेशः उक्तः अस्ति। तत्र अस्ति किं नटी चन्द्रग्रहणनिमित्तं भोजनानां ब्राह्मणानां कृते भोजन निर्माणं विदधाति। तदा सूत्रधारः आगत्य कथयति यत् न नास्ति। यतोहि भवती चन्द्रग्रहणं चिन्तयति परन्तु चन्द्रग्रहणं वस्तुतः नास्ति। तत्र श्लोकः अस्ति क्रूरग्रहः सकेतुश्चन्द्रमसम्पूर्णमण्डलमिदानीम् अभिभवितुमिच्छति बलात्
तस्मिन्नेव समये नेपथ्यतः एकं वाक्यम् आगच्छति, आ मयि स्थिते कः चन्द्रमपि भवितुमिच्छति बलात्। तत्र सूत्रधारः कथयति यत् क्रूरग्रहः स केतुः, केतुना सह क्रूरग्रहः राहुः, क्रूरग्रहः स केतुः चन्द्रमसं पूर्णमण्डलमिदानीम्। अत्र अस्ति सन्धिविच्छेदः अपि भिन्नतया अस्ति। चन्द्रम् असम्पूर्णमण्डलमिदानीम्, असम्पूर्णमण्डलं चन्द्रम्, अर्थात् चन्द्रगुप्तस्य शासनम् अधुना सम्पूर्णमण्डलं नास्ति, सप्तप्रकृतिमण्डलम् उच्यते। प्रकृतिमण्डले किं किं भवति, कोऽपि कथयिष्यति? ये मध्ये किमपि भिन्नमपि भवेत्। सप्तप्रकृतिमण्डले राजा, राज्यम्, अमात्यः, सुहृत् अर्थात् मित्रं, बलः, कोशः, दण्डश्च, इत्थं सप्तप्रकृतिमण्डलम् उच्यते। तर्हि सप्तम प्रकृतिमण्डलेन यदा पूर्णता भवति तदा किमपि राज्यं राज्यं जायते। अधुना तु चन्द्रगुप्तस्य राज्यम् आगच्छति एव, अतएव असम्पूर्णमण्डलं, चन्द्रम् असम्पूर्णमण्डलम्। अथवा अस्य भिन्नतया यदि अर्थं वयं कुर्मः, क्रूरग्रहः स केतुश्चन्द्रमसं पूर्णमण्डलमिदानीं, चन्द्रमस् इति शब्दः अपि अस्ति, चन्द्रस्य चन्द्रमस इति शब्दः अपि भवति, चन्द्रमसं पूर्णमण्डलमिदानीं, पूर्णमण्डलं चन्द्रमसम्। चन्द्र किं दिवसे भवति? पूर्णिमायां। तर्हि पूर्णिमायां तिथौ चन्द्रः यः भवति सः पूर्णमण्डलयुक्तः भवति। पूर्णिमायां 15 कलायुक्तः सः भवति। अत्रैव मम एकः अन्यः प्रश्नः अस्ति यत् चन्द्रे 16 कलाः उक्ताः सन्ति, पूर्णिमायां तु सः 15 कलायुक्तः एव भवति, तर्हि 16 कलायुक्तः चन्द्रमा कथं भवति? कोऽपि अस्य उत्तरं दद्यात्? पूर्णिमायां चन्द्रः 15 कलायुक्तः भवति, परन्तु वयं सर्वे जानीमः यत् चन्द्रः 16 कलायुक्तः भवति। तर्हि एका कला कुत्र? शिवस्य मूर्धनि भवति वा? भवतः गुरुः अपि तस्मिन्नेव समये अस्य उत्तरं दातुम् उत्सुकः आसीत्, परन्तु भवान् यदा उक्तवान् तर्हि सः मौनं स्वीकृतवान्। अस्तु, चन्द्रमसः, चन्द्रस्य एका कला सर्वदैव शिवस्य शिरसि विराजते। तर्हि 16 कलायुक्तः चन्द्रः अस्ति, परन्तु एका कला सर्वदैव शिवस्य शिरसि विराजते, शशिकला। मुद्राक्षसस्य मङ्गलाचरणं तथैव अस्ति। तर्हि असम्पूर्णमण्डलं चन्द्रं, तदेव तत् वाक्यं
वाक्यं श्रुत्वा सः कथयति आह कये समय स्थिते चंद्रम अभिभवितुमिच्छति बलात्। बलपूर्वकं कः अस्ति यह चंद्रम अर्थात चंद्रगुप्तम अभिभवितुमिच्छति। अनेन प्रकारेण चूलिका द्वारा तत्र प्रयोगातिशयस्य व्यवस्था नाटककारेण विशाखदत्तेन तत्र कृतमस्ति। तर्हि इत्थं तत्र भिन्नतया किञ्चित् आमुखम् अथवा प्रस्तावना स्थापिता अस्ति। अस्तु, इत्थं प्रस्तावनायाः त्रयः भेदाः भवन्ति। ते सन्ति कथोद्घातः, कथोद्घातस्यापि द्वैविध्यमस्ति। प्रथमः भेदः भवति यत्र वाक्यं गृहीत्वा, द्वितीयः भेदः भवति यत्र वाक्यार्थं गृहीत्वा। वाक्यमेव गृहीत्वा साक्षात् रङ्गं भवेत्, अथवा वाक्यार्थं गृहीत्वा रङ्गमञ्चोपरि पात्रप्रवेशः भवेत्। इत्थं द्विविधः कथोद्घातः भवति। पुनश्च प्रवृत्तके किं भवति, काल समय ऋतु इत्यादि वर्णितं भवेत्। पुनश्च तत्र श्लेषादि माध्यमेन रङ्गमञ्चोपरि पात्रस्य प्रवेशः भवेत्। तर्हि इत्थं तत्र किमस्ति, प्रवृत्तकम्। इदं एतादृशी प्रवृत्तिः भवति। तर्हि प्रवृत्तकम् इति रूपेण तत्र पात्रप्रवेशः भवति। अथवा तृतीयः भेदः भवति तत्र प्रयोगातिशयः। प्रयोगे आतिशय्यं, प्रयोगे किञ्चित् भिन्नं विशिष्टा स्थितिः यदा जायते तदा प्रयोगातिशयः इति भवति। तर्हि प्रस्तावनायाः अथवा अस्तु, इत्थम् आमुखस्य उल्लेखः जातः। अधुना तिथि अपि उल्लिखिता अस्ति, प्रहसनं च। तर्हि द्वयोः तु विवेचनम् अग्रे भविष्यति, परन्तु अत्रैव उक्तमस्ति यत् विध्यङ्गानि त्रयोदश विध्यङ्गानि भवन्ति, आमुखाङ्गानि अपि त्रयोदश भवन्ति। अतएव विध्यङ्गानि अथवा आमुखाङ्गानि त्रयोदश कानि भवन्ति तस्य उल्लेखः अत्र अस्ति। विध्यङ्गानि त्रयोदश कानि विध्यङ्गानि अत्र उल्लिखितमस्ति। उद्घात्य ते प्रपंच त्रिगते छलम वाक्केल्यधिबले गंडमवस्यन्दित नालिके असत प्रलाप व्याहार मृदवानी त्रयोदश। वस्तुतः धनंजयेन एतानि तत्र यथा भरतस्य नाट्यशास्त्रे उल्लिखितमस्ति। भरतस्य नाट्यशास्त्रे तथैव विवेचनं नास्ति। वस्तुतः अत्र यत् विवेचनमस्ति तद्विषये प्रश्नः आगच्छति। अस्तु, भवतु नाम, परन्तु ज्ञानी त्रयोदश उक्तानि तेषां विवेचनम् अग्रे भविष्यति। अधुना 10 निमिषाः समयः समाप्तः एव जायते। द्वितीयः विषयः, द्वितीयं प्रकरणं
इतः आरभते तथैव से अस्य विवेचनं भविष्यति। अस्तु, यदि कोऽपि प्रश्नः स्यात्। नास्ति कोऽपि प्रश्नः? वस्तुतः अद्य तु स्पष्टता एव आसीत्, अतः एव प्रश्नः अद्य आचार्य नमो नमः। अद्य तु विषयस्य बहु स्पष्टता दृश्यते, कोऽपि समस्या न। परन्तु अत्र लिखितमस्ति यथा रामजी उपाध्याय लिखति, तसरूपक में अंगों को आमुख का अंग कहा गया है। यह मत भरत के विरुद्ध पर। भरत के अनुसार वीथी के केवल 2 अंग उद्घात्यक और अवलगित आमुख के अंग हैं और शेष विथ्यंगों में कथा का उपक्षेपण न होने से प्रस्तावना का अंग बनने की योग्यता नहीं है, भले ही वे आमुख में आ जाएं। ऐसी स्थिति में धनंजय का सभी विथ्यंगों को आमुखांग मानना चिंत्य है, चिंतनीय है। तम ऐसा रामजी उपाध्याय लिखति यत् भारतः इत्थं न उक्तवान् अस्ति, परन्तु अत्र धनंजयः यथा लिखति सः विषयः चिन्तनीयः अस्ति यत् कथं एतानि त्रयोदश अंगानि आमुखस्यापि अंगानि अंगद्वयं सः कथयति, लिखति यत् अंगद्वयं तु प्रतीयते यत् आमुखस्य अंगरूपेण भवितुम् अर्हतः, परन्तु अन्यानि 11 अंगानि यद्यपि आमुखेषु आगच्छेयुः, परन्तु आमुखस्य अंगानि इति वक्तुं न शक्यते इति रामजी उपाध्याय अत्र लिखति। सः लिखति यत् भरतानुष्ठं नास्ति। अस्तु, स्थाने स्थाने बहुषु स्थानेषु नाट्यशास्त्रकाराणां मते वैभिन्यम् अस्ति, अन्यथा एकं नाट्यशास्त्रं तमासीत्, का आवश्यकता? आचार्याः, नाट्यदर्पणकारः कः अस्ति? नाट्यदर्पणकारः तो अहम् उक्तवान् एव। कथयतु कोऽपि। रामचंद्र गुणचंद्रः इति महोदय। विस्मृतवान् आसम्। रामचंद्रः गुणचंद्रस्य द्वावपि भ्रातरौ आस्ताम्। रामचंद्रः अग्रजः आसीत्, गुणचंद्रः अनुजः आसीत्। विशिष्टः विद्वान् आसीत्, तेन शताधिक पुस्तकानि लिखितानि सन्ति इति सूचना प्राप्यते। तेन नाटकानि अपि लिखितानि सन्ति, परन्तु गुणचंद्रस्य नाम्ना अन्यत् किञ्चिदपि न प्राप्यते। द्वावपि कस्य शिष्यौ आस्ताम्? एतौ द्वावपि चन्द्रस्य शिष्यौ आस्ताम्। तत्प्रदेशे ये शास्त्रकाराः अथवा कवयः सञ्जाताः सन्ति, तेषु हेमचन्द्रः सर्वाधिकः महत्त्वपूर्णः अस्ति। अन्येषु शास्त्रेषु अपि संस्कृतव्याकरणे अपि तस्य अस्ति। इत्थं सः बहु विशिष्टः
नास्तिकोऽपि प्रश्नः न। पूर्वमेव अद्य समापनं जातं, यदा कदापि अधिकः समयः भवति अद्य पूर्वमेव। अच्छा, एकः प्रश्नः मम मनसि अस्ति। दर्शनशास्त्रम् अधीतम्, अधुना नाट्यशास्त्रं भवति, परन्तु यत्संशास्त्रे रमते स्म तथा नाट्यशास्त्रे न भवति इति मम मनसि जायते। भवन्तः कथं विचारयन्ति? इदं सम्यक् अस्ति? अस्माकं कृते तु रुचिकरमेव, भवद्भिर्यत् प्रतिभाति। रुचिकरमस्ति। आम्, मध्ये नहीं, यदि रुचिकरम् अस्ति तर्हि नाट्यशास्त्रं भवेत्, दर्शनं भवेत्। अहम् अस्य विरोधं न करोमि। न, रुचिकरम् अस्ति, अस्माकं कृते तु उत्तमः। भवतु, तर्हि किञ्चित् भिन्नम् अस्ति। एतस्मिन् विषये ज्ञानं प्रायः न भवति, अत एव इदम् अस्ति विशिष्टं। तर्हि भवतु नाम, अन्यथा मम मनसि यदा कदापि जायते यत् असल वस्तुतः अस्ति किं, दर्शनशास्त्रे किञ्चित् स्वच्छन्दतया विषयप्रतिपादनं क्रियते। अत एव दर्शनशास्त्रं मह्यम् अधिकं रोचते। परन्तु भवतु नाम, नाट्यशास्त्रम् अपि बहु महत्त्वपूर्णम् अस्ति, अस्य प्रतिपादनं भवेत्। अस्तु, तर्हि नाट्यशास्त्रमेव भविष्यति। अत्र अधिकं रोचकम् अस्ति महोदय। भारतीजी किञ्चित् वक्तुम् इच्छति, कथयतु, कथयतु भारतीजी। अधिकं रोचकम् अस्ति नाट्यशास्त्रं महोदय। नाट्यशास्त्रं भवतु, तर्हि नाट्यशास्त्रमेव भवेत्। महोदय, मम एकः कथयतु भारती। आधुनिकरङ्गमञ्चे अपि किञ्चित् कथयतु भवान् भविष्यान्तरे। अग्रिमकक्षायां यदि मध्ये यदि किञ्चित् इत्थम् आगमिष्यति तदा अहं कथयिष्यामि। धन्यवादः। जी। महोदय, मम एकः बहुदिन प्रतीक्षारता आसं। मम एका जिज्ञासा वर्तते और निवेदनमपि वर्तते। अत्र यदा साक्षात्कारे वयं गच्छामः चेत् कीदृशी प्रश्नः भवति, शास्त्रे कुत्र कुत्र अस्ति बिन्दवः, तस्य बिन्दवस्य अवधानं वयं कुर्मः इति एकस्मिन् दिवसे मार्गदर्शनं भवतः पक्षतः भवेत्, तर्हि अस्माकम् उपकृतः भविष्यामः। नहीं, एतदर्थमेव तु मया काव्यलक्षणं यद्यपि नागच्छति, अत्र काव्यलक्षणस्य आवश्यकता नास्ति, परन्तु काव्यलक्षणं अर्थात् मम्मटस्य काव्यलक्षणम् उक्त्वा तत्र तस्य व्याख्यानं मया कृतं। तत्र के के प्रश्नाः भवन्ति, तेषां प्रश्नानामपि उत्तरम् अहं उक्तवान् आसम्। तत्तु वयं मध्ये मध्ये इदं कथयिष्यामि। मध्ये मध्ये तु महोदय उक्तवान् एव। मध्ये मध्ये तो भवति, मध्ये मध्ये तो अहं लिखामि अपि कुत्र कुत्र अस्ति, परन्तु अत्र सम्पूर्ण संस्कृतवाङ्मये यत्र किं भवति, तर्हि कुत्र कुत्र बिन्दवः अस्ति, वयं कस्य कस्य बिन्दवानाम् अवधानं कुर्मः सम्यक्तया। भवतु, यत् साक्षात्कारे केन प्रकारेण कः प्रश्नः आगमिष्यति, एतस्मिन् विषये कः कथयिष्यति। वस्तुतः भवत् पूर्वं यदि कोऽपि आगतः अस्ति, तत्र यत्
भवान् कथयतु एतस्मिन् विषये। अतएव साक्षात्कार विषये कः प्रश्नः आगमिष्यति अस्य कल्पना कर्तुं न शक्यते। तथापि केचन एतादृशाः प्रश्नाः भवन्ति। तद्दृष्ट्या अहम् आवश्यकतायां सत्यं प्रतिपादनं करिष्यामि। परन्तु अत्र तु अनेके एतादृशाः अपि सन्ति ये तु साक्षात्कारादिकं स्वीकृत्य आगतवन्तः सन्ति। ते तु अधुना शिक्षकाः सन्ति। तेषां कृते तु तत् आवश्यकं नास्ति। तथापि एतेषां कृते आवश्यकम् इत्थं भविष्यति यत् एते यदा साक्षात्कार स्वीकरणार्थं गमिष्यन्ति, विशेषज्ञरूपेण गमिष्यन्ति, तेषां कृते एते प्रश्नाः भविष्यन्ति। तर्हि भवतु नाम कथयिष्यामि, तं विषयं स्थापयिष्यामि, मध्ये मध्ये स्थापयिष्यामि। अस्तु, आं महोदय, शान्तिपाठं करिष्यामि इदानीम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। नमो नमः महोदय। प्रणमामि आचार्य। प्रणमामि।